श्री गणेशाय नमः। श्री कृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुष विग्रह श्रीवत्स कौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात् चक्रासि गदा शङ्खाद्युधायुधः देवकी नन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुना वेगसंहारी बलभद्रप्रियानुजः पूतना जीविता हरः शङ्कटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्द विग्रह नवनीत विलिप्तांगो नवनीत नटो नगः नवनीत नवाहारो मुचुकुंद प्रसादकः षोडस्त्री सहस्रेश त्रिभंगी मधुराकृतिः शुकवागमृतां धीर्न्दुर् गोविंदो योगिनां पतिः वत्सवाटचरो नन्तो धेनुकासुरभञ्जनः त्रिणीकृत त्रिनावर्तो यमलार्जुन भञ्जनः उत्ताल ताल भेता च तमाल श्यामलाकृतिः गोप गोपीश्वरो योगी कोटि सूर्य संप्रभा ईलापतिः परम ज्योतिर्यादवेन्द्रो यदुद्वः वनमाली पीतवासः परिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्त संचारी तुलसीदाम भूषणः स्यमन्तक मनेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परम पुरुषः मुष्टिकासुरचाणूर मल्लयुद्ध विशारदः संसार वैरिकंसारिर्मुरारिर्नरकान्तकः अनादि ब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपाल शिरश्छेता दुर्योधन कुलान्तकः विदुराक्रूरवर्दो विश्वरूप प्रदर्शकः सत्यवाक् सत्यसंकल्पः सत्यभामा रतो जयी सुभद्रा पूर्वजो विष्णुर् भीषम मुक्ति प्रदायकः जगद्गुरुर्जगन्नाथो वेणुनाद विशारदः वृषभासुर विध्वंसी बाणासुर करान्तकः युधिष्ठिर प्रतिष्ठाता बहिर्बर्हावतंसकः पार्थसारथिर्व्यक्तो गीतामृत महोदधिः कालिये फणिमाणिक्य रंजित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्र विनाशकः नारायणः परम ब्रह्म पन्नगाशन वाहनः जलक्रीडा समासक्तो गोपी वस्त्रपहारकः पुण्यश्लोक सतीर्थपादो वेद वैद्योदयानिधि सर्वतीर्थात्मकः सर्व ग्रहरूपी परात्परः एवं श्री कृष्णदेवस्य नामाष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघनं परमायुष्यवर्धनम् श्री कृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुष विग्रह
श्रीवत्स कौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात् चक्रासि गदा शङ्खाद्युधायुधः देवकी नन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुना वेगसंहारी बलभद्रप्रियानुजः पूतना जीविता हरः शङ्कटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्द विग्रह नवनीत विलिप्तांगो नवनीत नटो नगः नवनीत नवाहारो मुचुकुंद प्रसादकः षोडस्त्री सहस्रेशस् त्रिभंगी मधुराकृतिः शुकवागमृतां धीर्न्दुर् गोविंदो योगिनां पतिः वत्सवाटचरो नन्तो धेनुकासुरभञ्जनः त्रिणीकृत त्रिनावर्तो यमलार्जुन भञ्जनः उत्ताल ताल भेता च तमाल श्यामलाकृतिः गोप गोपीश्वरो योगी कोटि सूर्य संप्रभा ईलापतिः परम ज्योतिर् यादवेन्द्रो यदुद्वः वनमाली पीतवासः परिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारका नायको बली वृंदावनांत संचारी तुलसीदाम भूषणः स्यमन्तक मनेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परम पुरुषः मुष्टिकासुरचाणूर मल्लयुद्ध विशारदः संसार वैरिकंसारिर् मुरारिर्नरकान्तकः अनादि ब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपाल शिरश्छेता दुर्योधन कुलान्तकः विदुराक्रूरवरदो विश्वरूप प्रदर्शकः सत्यवाक् सत्यसंकल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर् भीषम मुक्ति प्रदायकः जगद्गुरुर्जगन्नाथो वेणुनाद विशारदः वृषभासुर विध्वंसी बाणासुर करान्तकः युधिष्ठिर प्रतिष्ठाता बहिर्बर्हावतंसकः पार्थसारथिर्व्यक्तो गीतामृत महोदधिः कालिये फणिमाणिक्य रंजित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्र विनाशकः नारायणः परम ब्रह्म पन्नगाशन वाहनः जलक्रीडा समासक्तो गोपी वस्त्रपहारकः पुण्यश्लोक सतीर्थपादो वेद वैद्योदयानिधि सर्वतीर्थात्मकः सर्व ग्रहरूपी परात्परः एवं श्री कृष्ण देवस्य नामाष्टोत्तरं शतं कृष्ण नामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघनं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुष विग्रह श्रीवत्स कौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात् चक्रासि गदा शङ्खाद्युधायुधः देवकी नन्दनः श्रीशो
नंद गोप प्रियात्मजः यमुना वेग संहारी बलभद्र प्रियानुजः पूतना जीविता हरः संकटासुरभञ्जनः नंद ब्रज जनानंदी सच्चिदानंद विग्रह नवनीत विलिप्तांगो नवनीत नटो नगः नवनीत नवाहारो मुचुकुंद प्रसादकः षोडस्त्री सहस्रेशस् त्रिभंगी मधुराकृतिः शुकवागमृतां दीर्न्दुर् गोविंदो योगिनां पतिः वत्सवाटचरो नन्तो धेनुकासुरभञ्जनः त्रिणीकृत तृणावर्तो यमलार्जुन भञ्जनः उत्ताल ताल भेता च तमाल श्यामलाकृतिः गोप गोपीश्वरो योगी कोटि सूर्य संप्रभा ईलापतिः परम ज्योतिर् यादवेन्द्रो यदुद्वः वनमाली पीतवासः परिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारका नायको बली वृंदावनांत संचारी तुलसीदाम भूषणः स्यमन्तक मनेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परम पुरुषः मुष्टिकासुरचाणूर मल्लयुद्ध विशारदः संसार वैरिकंसारिर् मुरारिर्नरकान्तकः अनादि ब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपाल शिरश्छेता दुर्योधन कुलान्तकः विदुराक्रूरवरदो विश्वरूप प्रदर्शकः सत्यवाक् सत्यसंकल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर् भीषम मुक्ति प्रदायकः जगद्गुरुर्जगन्नाथो वेणुनाद विशारदः वृषभासुर विध्वंसी बाणासुर करान्तकः युधिष्ठिर प्रतिष्ठाता बहिर्बर्हावतंसकः पार्थसारथिर्व्यक्तो गीतामृत महोदधिः कालिये फणिमाणिक्य रंजित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्र विनाशकः नारायणः परं ब्रह्म पन्नगाशन वाहनः जलक्रीडा समासक्तो गोपी वस्त्रपहारकः पुण्यश्लोक सतीर्थपादो वेद वैद्यो दयानिधि सर्वतीर्थात्मकः सर्व ग्रहरूपी परात्परः एवं श्री कृष्णदेवस्य नामाष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघनं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रह श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात् चक्रासि गदाशङ्खाद्युधायुधः देवकी नन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुना वेग संहारी बलभद्र प्रियानुजः पूतना जीविता हरः संकटासुरभञ्जनः
नंद ब्रज जनानंदी सचिदानंद विग्रह नवनीत विलिप्तांगो नवनीत नटो नगः नवनीत नवाहारो मुचुकुंद प्रसादकः षोडस्त्री सहस्रेशस् त्रिभंगी मधुराकृतिः शुकवागमृतां धीर्न्दुर् गोविंदो योगिनां पतिः वत्सवाटचरो नन्तो धेनुकासुरभञ्जनः त्रिणीकृत त्रिनावर्तो यमलार्जुन भञ्जनः उत्ताल ताल भेता च तमाल श्यामलाकृतिः गोप गोपीश्वरो योगी कोटि सूर्य संप्रभा ईलापतिः परम ज्योतिर्यादवेन्द्रो यदुद्वः वनमाली पीतवासः परिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कंजलोचनः मधुहा मधुरानाथो द्वारका नायको बली वृंदावनांत संचारी तुलसीदाम भूषणः स्यमन्तक मनेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परम पुरुषः मुष्टिकासुरचाणूर मल्लयुद्ध विशारदः संसार वैरिकंसारिर् मुरारिर्नरकान्तकः अनादि ब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपाल शिरश्छेता दुर्योधन कुलान्तकः विदुराक्रूरवरदो विश्वरूप प्रदर्शकः सत्यवाक् सत्यसंकल्पः सत्यभामा रतो जयी सुभद्रा पूर्वजो विष्णुर्भीषम मुक्ति प्रदायकः जगद्गुरुर्जगन्नाथो वेणुनाद विशारदः वृषभासुर विध्वंसी बाणासुर करान्तकः युधिष्ठिर प्रतिष्ठाता बहिर्बर्हावतंसकः पार्थसारथिर्व्यक्तो गीतामृत महोदधिः कालिये फणिमाणिक्य रंजित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्र विनाशकः नारायणः परं ब्रह्म पन्नगाशन वाहनः जलक्रीडा समासक्तो गोपी वस्त्रपहारकः पुण्यश्लोक सतीर्थपादो वेद वैद्यो दयानिधि सर्वतीर्थात्मकः सर्व ग्रहरूपी परात्परः एवं श्री कृष्ण देवस्य नामाष्टोत्तरं शतम् कृष्ण नामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघनं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात् चक्रासि गदाशङ्खाद्युधायुधः देवकी नन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीविताहरः सङ्कटासुरभञ्जनः नन्दव्रजजनानन्दी सचिदानंद विग्रह नवनीत विलिप्तांगो नवनीत नटो नगः नवनीत नवाहारो मुचुकुंद प्रसादकः
षोडस्त्रिसहस्रेशस् त्रिभंगी मधुराकृतिः शुकवागमृतां दीर्न्दुर् गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो धेनुकासुरभञ्जनः त्रिणीकृततृणावर्तो यमलार्जुनभञ्जनः उत्तालतालभेता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसम्प्रभा ईलापतिः परं ज्योतिर्यादवेन्द्रो यदुद्वः वनमाली पीतवासः परिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदाम भूषणः स्यमन्तकमनेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकासुरचाणूर मल्लयुद्धविशारदः संसारवैरिकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्छेता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बहिर्बर्हावतंसकः पार्थसारथिर्व्यक्तो गीतामृतमहोदधिः कालिये फणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडा समासक्तो गोपीवस्त्रापहारकः पुण्यश्लोकसतीर्थपादो वेदवैद्योदयानिधिः सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नामाष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघनं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात् चक्रासि गदाशङ्खाद्युधायुधः देवकी नन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीविता हरः शङ्कटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्द विग्रह नवनीतविलिप्ताङ्गो नवनीतनटो नगः नवनीतनवाहारो मुचुकुन्दप्रसादकः षोडस्त्रिसहस्रेशस् त्रिभंगी मधुराकृतिः शुकवागमृतां दीर्न्दुर् गोविन्दो योगिनां पतिः वत्सवाटचरोऽनन्तो
धेनुकासुरभञ्जनः त्रिणीकृत त्रिनावर्तो यमलार्जुनभञ्जनः उत्तालतालभेता च तमालश्यामलाकृतिः गोपगोपीश्वरो योगी कोटिसूर्यसम्प्रभा ईलापतिः परम ज्योतिर्यादवेन्द्रो यदुद्वः वनमाली पीतवासः परिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारकानायको बली वृन्दावनान्तसञ्चारी तुलसीदाम भूषणः स्यमन्तकमनेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परमपुरुषः मुष्टिकासुरचाणूर मल्लयुद्धविशारदः संसारवैरिकंसारिर्मुरारिर्नरकान्तकः अनादिब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपालशिरश्छेता दुर्योधनकुलान्तकः विदुराक्रूरवरदो विश्वरूपप्रदर्शकः सत्यवाक् सत्यसङ्कल्पः सत्यभामारतो जयी सुभद्रापूर्वजो विष्णुर्भीष्ममुक्तिप्रदायकः जगद्गुरुर्जगन्नाथो वेणुनादविशारदः वृषभासुरविध्वंसी बाणासुरकरान्तकः युधिष्ठिरप्रतिष्ठाता बहिर्बर्हावतंसकः पार्थसारथिर्व्यक्तो गीतामृतमहोदधिः कालिये फणिमाणिक्य रञ्जितश्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्रविनाशकः नारायणः परं ब्रह्म पन्नगाशनवाहनः जलक्रीडा समासक्तो गोपीवस्त्रापहारकः पुण्यश्लोकसतीर्थपादो वेदवैद्योदयानिधि सर्वतीर्थात्मकः सर्वग्रहरूपी परात्परः एवं श्रीकृष्णदेवस्य नामाष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघनं परमायुष्यवर्धनम् श्रीकृष्णः कमलानाथो वासुदेवः सनातनः वसुदेवात्मजः पुण्यो लीलामानुषविग्रहः श्रीवत्सकौस्तुभधरो यशोदावत्सलो हरिः चतुर्भुजात् चक्रासि गदाशङ्खाद्युधायुधः देवकी नन्दनः श्रीशो नन्दगोपप्रियात्मजः यमुनावेगसंहारी बलभद्रप्रियानुजः पूतना जीविताहरः सङ्कटासुरभञ्जनः नन्दव्रजजनानन्दी सच्चिदानन्द विग्रह नवनीत विलिप्तांगो नवनीत नटो नगः नवनीत नवाहारो मुचुकुंद प्रसादकः षोडस्त्री सहस्रेशस् त्रिभंगी मधुराकृतिः शुकवागमृतां धीर्न्दुर् गोविंदो योगिनां पतिः वत्सवाटचरो नन्तो धेनुकासुरभञ्जनः त्रिणीकृत त्रिनावर्तो यमलार्जुनभञ्जनः उत्तालतालभेता च तमालश्यामलाकृतिः
गोप गोपीश्वरो योगी कोटि सूर्य समप्रभा ईलापतिः परम ज्योतिर् यादवेन्द्रो यदुद्वः वनमाली पीतवासः परिजातापहारकः गोवर्धनाचलोद्धर्ता गोपालः सर्वपालकः अजो निरञ्जनः काम जनकः कञ्जलोचनः मधुहा मधुरानाथो द्वारका नायको बली वृंदावनांत संचारी तुलसीदाम भूषणः स्यमन्तक मनेर्हर्ता नरनारायणात्मकः कुब्जा कृष्णाम्बरधरो मायी परम पुरुषः मुष्टिकासुरचाणूर मल्लयुद्ध विशारदः संसार वैरिकंसारिर् मुरारिर्नरकान्तकः अनादि ब्रह्मचारी च कृष्णाव्यसनकर्षकः शिशुपाल शिरश्छेता दुर्योधन कुलान्तकः विदुराक्रूरवरदो विश्वरूप प्रदर्शकः सत्यवाक् सत्यसंकल्पः सत्यभामारतो जयी सुभद्रा पूर्वजो विष्णुर्भीषम मुक्ति प्रदायकः जगद्गुरुर्जगन्नाथो वेणुनाद विशारदः वृषभासुर विध्वंसी बाणासुर करान्तकः युधिष्ठिर प्रतिष्ठाता बहिर्बर्हावतंसकः पार्थसारथिर्व्यक्तो गीतामृत महोदधिः कालिये फणिमाणिक्य रंजित श्रीपदाम्बुजः दामोदरो यज्ञभोक्ता दानवेन्द्र विनाशकः नारायणः परं ब्रह्म पन्नगाशन वाहनः जलक्रीडा समासक्तो गोपी वस्त्रपहारकः पुण्यश्लोक सतीर्थपादो वेद वैद्योदयानिधि सर्वतीर्थात्मकः सर्व ग्रहरूपी परात्परः एवं श्री कृष्णदेवस्य नामाष्टोत्तरं शतम् कृष्णनामामृतं नाम परमानन्दकारकम् अत्युपद्रवदोषघनं परमायुष्यवर्धनम्